विश्वविद्यालयस्य प्राचार्याः, शिक्षकाः, प्रशिक्षकाः, विद्यार्थी विद्यार्थिनीयः तिरुपतौ संस्कृत विश्वविद्यालये अद्य शक्तिविशिष्टाद्वैत सिद्धान्तोपरि शास्त्रसंगोष्ठी प्रचलति इतीदम् अत्यन्तम् आनन्दास्पदं विषयं वर्तते। शक्तिविशिष्टाद्वैत सिद्धान्तं सनातन सिद्धांतं वर्तते। कृतयुगतः एव प्रतियुगे शिवस्य आदेशानुसारेण भूलोके अवतारं स्वीकृतवन्तः पंचाचार्याः तैः प्रतियुगे संस्थापितः अयं सिद्धान्तः। शक्तिविशिष्टाद्वैत सिद्धान्तस्य विचाराः अत्यंत श्रेष्ठाः, सर्वसुंदराः, सर्वशास्त्र प्रमाणिताः वर्तन्ते। शक्तिविशिष्टाद्वैत सिद्धान्तस्य पदनिर्वचनम् एवं वर्तते। शक्तिविशिष्टाद्वैतं नाम किम्? शक्तिविशिष्टाद्वैतः नाम शक्तिश्च शक्तिश्च शक्ति ताभ्यां विशिष्टौ जीवेशौ तयोरद्वैतं शक्तिविशिष्टाद्वैतम्। शक्तिविशिष्टाद्वैत पदस्य निर्वचनमिदम्। शिवः शक्तियुक्तः वर्तते। तस्य शिवस्य अंशभूतः जीवात्मापि शक्तियुक्तः एव वर्तते। एवं शक्तियुक्तः जीवः शक्तियुक्तः शिवश्च तयोरद्वैतमेव शक्तिविशिष्टाद्वैतम् इति निर्वचनं क्रियते। शक्तिविशिष्टाद्वैतं सनातन दर्शनं समन्वय दर्शनं च वर्तते। अस्य दर्शनस्य विषये किंचित चिंतयते चेत् सामान्यतया दर्शन विषये शिवः, शक्तिः, जीवः, जगत्, बन्धः, मोक्षः, मोक्षोपायश्च एतेषां सर्वेषां विषयाणाम् अधिकृत्य यत् चिन्तनं क्रियते तदेव दर्शनमिति, दर्शनशास्त्रमिति शास्त्रेषु प्रपञ्चितं वर्तते, शास्त्रेषु प्रतिपादितं वर्तते। शक्तिविशिष्टाद्वैत सिद्धांतं समन्वयात्मकं सिद्धांतं वर्तते।
ईश्वरस्य विषये केचन ईश्वरः सगुण इति केचनश्च ईश्वरः निर्गुणः इति प्रतिपादयन्ति। परन्तु वीरशैव दर्शने शक्ति विशिष्टाद्वैत दर्शने शिवः केवलः सगुणो नास्ति, केवलः निर्गुणोऽपि नास्ति, सः सगुण निर्गुणोभय रूपः इति प्रतिपाद्यते। सगुण निर्गुणोभय रूपः इति प्रतिपाद्यते। तदर्थमेव सूक्ष्मागमे उक्तम् शिवस्तु सच्चिदानंद लक्षणः परमेश्वरः पूज्य पूजक भावेन निर्गुणः सगुणोऽभवत्, निर्गुणः सगुणोऽभवत्। शिवः वस्तुतः निर्गुणः एव वर्तते, तथापि भक्तान् अनुग्रहीतुं भक्तस्योपरि कृपा कर्तुं सगुण रूपं धृत्वा स एव सगुणः भवति। तदर्थं सगुण निर्गुणय विषये विवादः मास्तु इति शक्ति विशिष्टाद्वैत सिद्धान्तः प्रतिपादयति। एवमेव सः शिवः केवलः एकः एव नास्ति, शक्ति विशिष्टः वर्तते। सदा शक्ति विशिष्ट एव शिवः। न शिवेन विना शक्तिः न शक्तिरहित शिवः। पुष्पगन्धवदन्योन्यं मारुताम्बरयोरिव। सः शिवः सगुणावस्थायां निर्गुणावस्थायाम् अवस्थाद्वयेपि शक्ति विशिष्टः एव वर्तते। तथैव तदर्थमेव तस्मिन् शिवे शक्तिः अविनाभाव संबंधेन वर्तते इति शक्ति विशिष्टाद्वैत सिद्धान्ते प्रतिपादनं क्रियते। तस्य शिवस्य अंशभूतः जीवः। जीवम् अधिकृत्य दर्शनशास्त्रे वादद्वयं प्रतिपाद्यते। जीवः विभुः इति केचन वदन्ति, जीवः अणु इति केचन वदन्ति। अणुवादं विभुवादम् इति वादद्वयं शास्त्रेषु प्रचलितं प्रपञ्चितं च। वीरशैव सिद्धान्ते शक्ति विशिष्टाद्वैत सिद्धान्ते जीवस्य अणुत्वमेव स्वीकृतं वर्तते। यतोहि श्रुतिषु वेदेषु उपनिषत्सु भगवद्गीतासु च जीवस्य लोकांतर गमनं प्रति अनेकानि प्रमाणानि उपलभ्यन्ते। पितृलोकं गच्छति, उत्तरोत्तर लोकं गच्छति, पितृलोकं गच्छति, स्वर्गं गच्छति इति। जीवस्य विभुत्वे विभु परिमाणवादं स्वीकृते चेत् गमनागमनस्य संभवम् असाध्यम्। अणु परिमाणं स्वीकृते चेदेव गमनागमनस्य संभवं जायते। तदर्थं श्रुतिवाक्येषु उपनिषद्वाक्येषु भगवद्गीतावाक्येषु समन्वय साधनार्थं शक्ति विशिष्टाद्वैत सिद्धान्ते जीवस्य अणुवादमेव स्वीकृतम्, अणु परिमाणमेव प्रचलितं प्रतिपादितं च वर्तते। अयं जीवः
शिवेन साकं भेदेन वर्तते अभेदेन वर्तते इति चर्चा कृते भेदाभेदद्वयमपि शक्ति विशिष्टाद्वैत सिद्धान्ते स्वीकृतं वर्तते। यदा जीवः बद्धावस्थायां वर्तते तदा शिवेन साकं जीवस्य भेदः एव वर्तते। स एव जीवः साधनां कृत्वा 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 यदा जीवन्मुक्तः भवति तदा स एव जीवः शिवेन साकं अभेदेन वर्तते। मोक्षावस्थायाम् अभेदः बद्धावस्थायां भेदः इति भेदाभेदद्वयस्य समन्वयमपि शक्तिविशिष्टाद्वैत सिद्धान्ते कृतं प्रतिपादितं च वर्तते। एवमेव श्रुतिषु जीव परमात्मनोः क्वचित् द्वैतपराणां वाक्यानां दर्शनं जायते, क्वचित् अद्वैतपराणां वाक्यानां दर्शनमपि लभ्यते। एवं द्वैतपरश्रुतिवाक्यानां अद्वैतपरश्रुतिवाक्यानां समन्वयं करणीयं चेत् भेदस्य अभेदस्य च स्वीकारम् अनिवार्यरूपेण करणीयं वर्तते। तदर्थमेव समन्वय साधनार्थं भेदाभेदस्य समन्वयं शक्तिविशिष्टाद्वैत सिद्धान्ते कृतम् अस्ति। तत्र एतद् विचारं समर्थनार्थं कीटभ्रमर न्यायमपि प्रमाणरूपेण दीयते। मानवः शिवयोगेन शिवो भवति केवलं, कीटः भ्रमरध्यानेन कीटोपि भ्रमरायते। यदा कीटः कीटरूपेण वर्तते तदा कीट भ्रमरयोर्मध्ये भेदः एव वर्तते। यदा कीट एव भ्रमररूपं धारयति, कालान्तरे भ्रमरस्वरूपं धारयति, तदा कीट भ्रमरयोर्मध्ये कोऽपि भेदः न वर्तते। कीटः भ्रमर एव जायते। तथैव बद्धावस्थायां जीव परमात्मनोः भेदः वर्तते। स जीव एव यथा कीटः भ्रमररूपं धारयति तथा जीवः परमात्मस्वरूपम् अनुभवति। शिवोऽहमिति भावः, शिवोऽहमिति ज्ञानं यदा जागृतं भवति तदा जीव एव परमात्मस्वरूपं शिवस्वरूपं धारयति। तदा शिव जीवयोर्मध्ये किंचिदपि कोऽपि भेदः द्रष्टुं न शक्यते। एवं भेदाभेदयोः समन्वयं शक्तिविशिष्टाद्वैत सिद्धान्ते क्रियते। शक्तिविशिष्टाद्वैत दर्शने मोक्षः किम्? सामरस्यात्मकः मोक्षः शक्तिविशिष्टाद्वैत सिद्धान्ते स्वीकृतः। अंगः लिंगे, जीवः शिवे समरस रूपेण यदा एकाकारं धारयति स एव मोक्ष इति अस्मिन् सिद्धान्ते प्रतिपाद्यते। जले जलमिव न्यस्तं वह्नौ वह्निरिवार्पितं
परे ब्रह्मणि लीनात्मा विभागेन न दृश्यते, विभागेन न दृश्यते। यथा जले जलम न्यस्ते, यथा अग्नौ वह्नौ वह्निः मिलति, तथैव जीवः परमात्मनि मिलति एक रूपं धारयति, स एव मोक्षः इति अस्मिन् सिद्धान्ते प्रतिपाद्यते। एतद्रूपं मोक्षं प्राप्तुं मोक्षोपायः क वर्तते? केचन कर्म एव मार्गः इति वदन्ति, केचन उपासना एव मार्गः इति वदन्ति, केचन ज्ञानमार्ग एव उत्कृष्टः इति वदन्ति, केचन अन्ये अन्ये मार्गान् अन्यान् मार्गान् प्रतिपादयन्ति। परन्तु वीरशैव शक्तिविशिष्टाद्वैत सिद्धान्ते ज्ञानं कर्म उपासना भक्ति सर्वे मार्गाः मोक्षोपाय रूपेण स्वीकृताः सन्ति। विशेषरूपेण ज्ञान मार्गस्य प्राशस्त्यं स्वीकृतवन्तः कर्म मार्गं निराकुर्वन्ति, कर्म मार्गस्य प्राशस्त्यं स्वीकृतवन्तः ज्ञान मार्गं निराकुर्वन्ति। परन्तु वीरशैव शक्तिविशिष्टाद्वैत सिद्धान्ते ज्ञानस्य कर्मस्य च मार्गान् समान प्राशस्त्य रूपेण स्वीकृत्य मोक्षोपायेषु अपि समन्वयं साधितं वर्तते। तदर्थम् उपमा दीयते, अंधपंगुवदन्योन्यं सापेक्षे ज्ञानकर्मणि फलोत्पत्तौ विरक्तस्तु तस्मात् तद्वयमाचरेत्, तस्मात् तद्वयमाचरेत्। एकं नगरं गन्तुं केवल अंध एव न शक्नोति, अंधः एक एव नगरं गन्तुं न शक्नोति, तथैव पंगु अपि एक एव नगरं गन्तुं न शक्नोति। अंधस्यः दृष्टिः नास्ति, मार्गः न दृश्यते, तदर्थं गन्तुं सः न शक्नोति। तथैव पंगुः मार्गः दृश्यते, गन्तुं पादौ न सन्ति, न स्तः, तदर्थं पंगु अपि गन्तुं न शक्यते। यदि अंधः पंगुश्च परस्परं मिलन्ति, द्वे अपि मिलित्वा सरलतया सुलभतया नगरं प्रति गन्तुं शक्नुवन्ति, तथैव पंगुः अंधः मिलित्वा यथा नगरं गन्तुं शक्नुवन्ति, तथैव ज्ञानं कर्म च मिलित्वा भगवद्रूपं शिवरूपं नगरं गन्तुं शक्नुवन्ति इति प्रतिपादनं शक्तिविशिष्टाद्वैत सिद्धान्ते क्रियते। अंधः कर्म, पंगु ज्ञानं, ज्ञानं गन्तुं न शक्यते, पंगु कर्म द्रष्टुं न शक्यते। द्वे यदि मिलति चेत् मोक्षं प्राप्तुं सुलभतया शक्नुवन्ति इति शक्तिविशिष्टाद्वैत सिद्धान्ते मोक्षोपायानामपि समन्वयं साधितं वर्तते। एवमेव जगत्स्वरूपं, जगत्स्वरूप विषये केचन जगदिदं मिथ्या इति वदन्ति, केचन सिद्धान्ते जगदिदं सत्यमिति
अपि प्रतिपादनं कुर्वन्ति। केचन विवर्त इति, केचन विकार इति वदन्ति। वीरशैव सिद्धान्ते अविकृत परिणामवादं स्वीकृत्य जगत् स्वरूप विषयेपि समन्वय एव साधितः वर्तते। कूर्मान्वन्यायेन अस्य प्रतिपादनं क्रियते। यथा कूर्मः स्वस्य अंगानां क्वचित् प्रसारणं कुर्वन्ति, क्वचित् प्रसारणं करोति, क्वचित् संकुचितं च करोति। संकुचितं कृते प्रसारं कृतेपि कूर्मस्य स्वरूप विषये किंचित् व्यत्यासः, किंचित् विकारः न आयाति। तथैव शिवः यदा जगत् स्वरूपेण विकासो भवति, शिवेपि किंचित् विकारः न आगच्छति इति प्रतिपादनं कृत्वा जगदिदं सत्यमिति प्रतिपादनं क्रियते। वस्तुतः विचार्यते चेत् अस्ति, भाति, प्रिय, नाम, रूप इति पंच विषयाः सर्वेषु वस्तुषु वर्तन्ते एव। अस्ति, भाति, प्रिय एतत्त्रयं सर्वेषु विषयेषु, सर्वेषु वस्तुषु किंचिदपि व्यत्यासं न भवत्येव, तथैव वर्तन्ते। नाम रूपद्वयं सदा परिवर्तनं भवति। नामरूपेषु परिवर्तनं भवति। अस्ति, भाति, प्रियेषु परिवर्तनं क्वचिदपि न भवति। अस्ति, भाति, प्रिय विषयाणाम् अधिकृत्य जगदिदं सत्यं भवति। नाम रूप विषयम् अधिकृत्य जगदिदं मिथ्या भवति इति वीरशैव सिद्धान्ते प्रतिपादनं कृत्वा जगद् विषयेपि समन्वयमेव साधितं वर्तते। एवं शक्तिविशिष्टाद्वैत सिद्धान्ते दार्शनिके ये विषया वर्तन्ते ते सर्वेपि समन्वयभूताः, समन्वयरूपाः वर्तन्ते इति अस्माभिः ज्ञायते। अस्मिन् विषये एव अद्य मध्याह्नगोष्ठ्यां पुनः श्वः परश्वश्च विस्तृतरूपेण गोष्ठ्यां चिन्तनं भवति। तदधिकृत्य सर्वेपि श्रद्धया भागं स्वीकृत्य शास्त्रसंगोष्ठ्यायाः यशस्वी कुर्मः। एतदर्थं विशेषरूपेण काशी पीठस्य नूतन जगद्गुरवः मल्लिकार्जुन विश्वाराध्य महास्वामिनः बहु प्राचीनतः संकल्पं कृतवन्तः स्मः। तेषां संकल्पः इदानीं साकारो जायते इति महतीव आनन्दास्पदो विषयः। एतेषां संकल्पस्य साकारं करणार्थं गणपतिभट्ट महोदयानां परिश्रमः श्लाघनीयः, अभिनन्दनीयः वर्तते। तेषां प्रयत्नेन एव इदानीम् इयं संगोष्ठी प्रारब्धा वर्तते। अस्याः संगोष्ठ्याः उद्देश्यः भविष्यति काले अस्मिन् विश्वविद्यालये
शक्ति विशिष्टाद्वैत सिद्धांत विषये अध्ययन पीठस्य स्थापनं भवतु इति उद्देशः वर्तते। वयम् आशास्महे भविष्यति काले अवश्यमेव अस्मिन् विश्वविद्यालये शक्ति विशिष्टाद्वैत अध्ययन पीठस्य स्थापनं भवति इति वयं विश्वासेन आशास्महे। यतोहि शक्ति विशिष्टाद्वैत सिद्धान्तस्य मूलम् आंध्र प्रदेशमेव वर्तते। यतोहि अस्य सिद्धान्तस्य स्थापकेषु पंचाचार्येषु जगद्गुरुत्रयः आंध्रतः एव आगतवन्तः। तदर्थम् आंध्र प्रदेशस्य ये केचन विश्वविद्यालयाः सन्ति तेषु सर्वप्रथमं तिरुपति विश्वविद्यालयस्य पीठस्य स्थापनं यदि भवति अयं विश्वविद्यालय एव तस्मिन् विषये सर्वप्रथमः इति कीर्तिमान् अपि भवति इति अस्माकम् अभिप्रायः वर्तते। तदर्थं कृतभूरि परिश्रमाणां गणपति भट्ट महोदयानां विशेषरूपेण इदानीम् अभिनन्दनं कृत्वा एतदर्थम् अस्माकं कुलपति महोदयः अपि अत्र सभायाम् आगत्य कार्यबाहुल्य निमित्तेन तेषाम् अभिप्रायम् उक्त्वा निर्गतवन्तः। तेषामपि सहायं सहकारम् अत्र स्मरणं च कृत्वा तेभ्यः अपि अभिनन्दनं प्रदाय अस्यां सभायां अनेकानां विदुषां पुरस्कारः जातः। तेषु विद्वांसः कृष्णमूर्ति शास्त्री महोदयः वेदांत भास्कर इति पुरस्कारेण सुशोभिताः वर्तन्ते। तथैव मणिद्राविड शास्त्री महोदयाः दर्शन सुधाकर इति पुरस्कारेण विभूषिताः सन्ति। एवमेव अस्माकं प्रियाः के गणपति भट्ट महोदयः दर्शन वारिधिः इति पुरस्कारेण पुरस्कृताः सन्ति। तथैव अस्माकम् आचार्य रेवण सिद्धांति महोदयाः शिवागम सुधाकरः इति पुरस्कारेण सुशोभिताश्च वर्तन्ते। तेभ्यः सर्वेभ्योऽपि विशेष अभिनन्दनं व्याहरित्वा अस्यां संगोष्ठ्यां दूरतः विदूरतः विभिन्न भागतः अनेके आचार्याः शिवाचार्याश्च आगताः सन्ति। तेभ्योऽपि मंगलाशीर्वादं प्रकटीकृत्य अनेके आचार्याः प्राचार्याः विद्यार्थिनः अपि आगतवन्तः। तेभ्योऽपि मंगलाशीर्वादान् प्रकटीकृत्य आशीर्वचनस्य पूर्ण विरामं दास्यामः। ओम शांति।